सप्तम विघ्न राजन च धूम्रवर्णं तथात्मनानवम बालचन्द्रम च दशमं तु विनायक एकादशं गणपति द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्धं यपरे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं विद्यार्थे लभते विद्या धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गते जपे तं गणपति सूत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः मोरया रे बापा मोरया रे बापा मोरया।